वितं किसी जातयं पशुत्वास्य चक्रे बाय गया नारायणामाश्रये तस्मादं यज्ञतं सर्वभूतं विचेतमानिजगिरे छन्दगुंगे साजिगरे तस्मादं अजित्य तस्मादजायते तस्मादतवा अजायन्तं ईजो भयादते गावः जगिरे तस्माकं तस्माज्जाता अजावयः तं यज्ञं महत्प्रोक्षणं पुरुषं जातं गतः तेन देवा अयजन्त साध्यास्यच्चये यतं पुरुषं वददुतपिता कल्पयेनं मुखं किमासि दिगिं बाहु किमुरोपादा उच्यते ब्राह्मणो अस्य मुखारसीद बाहु राजन् कीर्ते उत्तरस्येदं भस्य पदाभ्यं गुंगसूद्रो अजायते चंद्रमा मनसो जातस्य सूर्यो अजायते सूत्रातं वायुः प्राणस्य मुखाद् अग्निर्जायते नाभ्य आसिदन्तरिक्षगुंसीरो सर्ववर्तते पादाभ्यां भूमिर्जिते द्योतातं तथा लोकम् अकल्पयेयं यत् पुरुषे हविषा देवे यज्ञैरन्नवन्तं यावतन्तं अस्यासि ददाजयं ग्रीष्मम् इदं सर्वं त्वायि सप्तास्यसनं परिदयस्त्री सप्ततमदिकेतः देवायदं यज्ञं धर्मम् अवधनं पुरुषं भवतु यज्ञं यज्ञमयजन्त देवास्तं धर्माय प्रथमामनायसनं देहनाकमहिमाना सचन्तयत्र परमे साध्या सन्ति देवाः आदत्त संगते पितृवेरसाच विश्वकर्म समवत्ताग्रे तत्त्वाश्चादिधूते नेतिकर्णं मतत्तदेवत्वमाजान अग्रे वेदाहमेतं पुरुषं महात्महादित्यवर्णं तं संप्रतातं तमेव विदित्वात्मत्मे निधानय पन्थाभिरिव्यायनाय प्रजापतिश्चरित्रगर्भे अन्तर्जायमानो बहुधा विजायते तत्तयौने पश्यन्ति धियात् अस्मिन्नः तत्त्वभूरोणानि विश्ववाः